ओम सर्वे वै देवा देवीमपदस्तु काचित्त्वं महादेवीति सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तप्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि वेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोद्ध्वं च नित्यश्चाहम् अहं रुद्रेभिर्वसुभिस्तदामि अहमादित्यै उपविश्वदेवैः अहं मित्रा वरुणा भुवो विधर्मे अहमिन्द्राग्नि अहमश्विना भुवौ अहं सोमं त्वष्टारं भूषणं भगं ददामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं ददामि अहं ददामि द्रविणं हविष्वते सुप्राते यजमानाय सुन्वते अहं राष्ट्री शङ्गमनी वसूनां जिगीषी प्रथमा यज्ञयानाम् अहं सुवे पितरमस्य मूर्धन्म यदो चोर्तेन्द्रसमुद्रे